सत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसाद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गंगा सुभाशोभते राजते सारमायस्य वामी सदा यः प्रसन्नाननो भाति भव्यस्य तं सत्यनारायणं विष्णुमीशं भजे। संकटे संगरेयं जन सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिय सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मण साधु वैश्यस्य तुङ्गध्वजो ये भवद्विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं प्रभुं सत्यनारायणं विश्वमीशं भजे। येन च ब्रह्मबालस्तृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दै मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरभावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै। इति श्री सत्यनारायणाष्टकं सम्पूर्णम्।